ॐ श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। अथ षडङ्गन्यासः। हरिः ॐ मनो ज्योतिर्जुखतामाजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्टं जज्ञगुंसमिमन्दधातु विश्वे देवास इहमादयन्तामों प्रतिष्ठ हृदयाय नमः। ॐ अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्म जह्वा इव प्रवयामुज्जिहानाः प्रभानवः सिस्रतेनाकमच्छ शिरसे स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजा तमग्निं कविगुं सम्राजमतिथिं जनानामासन्ना पात्रं जनयन्त देवाः शिखायै वोषट् मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्बरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात संबाहुभ्यां धमति सम्पतत्रैर्द्यावा भूमि जनयन् देव एकः नेत्रत्रयाय वौषट्। ॐ मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो बधिरेह विखमन्तः सदमित्वा हवामहे अस्त्राय फट्। ध्यानम्। ॐ ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्ताद्स्तुतममरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। श्रीगणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप्जगत्यनुष्टुपङ्क्त्या सह बृहतुष्णिहा ककुप्सूचिभिः शम्यन्तु त्वा द्विपदाश्च तुक्पदास्त्रिपदाश्च खट्पदाः विछन्दाश्च सछन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वे खां पन्था मनुदृश्य धीरा अन्वालेभिरे रथ्यो नरश्मिन्न जज्जाग्रतो दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मनीखिणो जज्ञे कृण्वन्ति विदथे खुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जतप्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं
जेन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामजजो गोखे जस्मिन् प्रतिष्ठिता रथनाभा विवाराः जस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यान्ने नीयते भेषुभृब्बा जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीरेखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वात्यतिष्ठदशाङ्गोलं पुरुख एवेदगुं सर्वं जद्भूतं जच्च भाव्यम् उतामेतत्वश्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायाश्च पुरुखः पादोष्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुखः पादोस्येहा भवत् पुनः ततो भिक्वं व्यक्रामत्सासना नशने अभि ततो विराडजायत विराजो अधिपुरुखः स जातो अत्यरिच्यत पश्चाद् भूमिमथो पुरः तस्मादन्यात् सर्वहुतः संभृतं प्रेखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मादन्यात् सर्वहुतरिचः सामानि जज्ञिरे छन्दा गुंषि जज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः तं जज्ञं बरेः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च जे जत्पुरुखं व्यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यः पद्भ्यां गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशेषणोद्यौः समवर्तत पद्भ्यां भूमिर्दिसहस्रोत्रान् तथा लोका अकल्पयन् जद्पुरुखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासीदाजङ्ग्रीक्ष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रीः सप्तसमिधः कृताः देवा जज्ञगन्तन्वाना अबध्नन् पुरुखं पशुम् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नातेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अधिभ्यः संभृतः पृथिव्यैरशाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव वेदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते
तस्य जोनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थ्रुभुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् दस्त्वैवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रेश्च ते लक्ष्मीश्च पत्न्या वहो रात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यातम् इष्णन्निखाणामुम्म इखाण सर्वलोकम् इखाण हरिः ॐ मा आशुः शिशानो बृखभो न भीमो घना घनः क्षोभणश्च रेखणीनाम् संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिखेण जिष्णुना जुतकारेण दुश्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं जुधो नर इकुहस्तेन वृष्णा स इकुहस्तैः स निखङ्गिभिर्वशे सगुंसृष्टा स युध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहु सद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमृणो जुधा जयन्नस्माकमेध्यविता रथानाम् बलविज्ञायस्थवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुंसजाता अनुवीरयध्वमिन्द्रगुंसखायो अनुसगुंरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्योरिन्द्रः दुश्यवनः प्रेतनाखाड्डयुध्योष्माकगुंसेना अवतप्रयुत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुषर्ध उग्रह्म महामनसां भुवनच्यवानां घोखो देवानां जयतामुदस्थात उद्धरेखयमघवन्नायुधान्युत्सत्वनामामकानामनागुंषि उद्वृत्रहन्वाजिनां वाजिनान्युद्रथानां जयतां जन्तुघोखाः अस्माकमिन्द्रः संवृते खुध्वजे खुस्माकञ्जा इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवता हवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेः अभिप्रेहि निर्दह हृत्सु शोकैरन्धेना मित्रास्तमसा सचन्ताम् अवसृष्टा परापतशरव्ये ब्रह्म सगुंषिते गच्छामित्रान् प्रपद्यश्व मामीखाङ्कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म यच्छतो उग्रावः सन्तु बाहवो नादृख्या जथा सथ असौजासेना मरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गुहततमसा पव्रते न जथामि अन्यो अन्यन्न जानन्न
यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतो विश्वाः शर्म यच्छतो मर्माणि ते बर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तो हरिः ॐ बिभ्राट् बृहत् पिबतु सौम्यं मध्वायुर्दधज्ञपता वविहृतं बातजूतो जो अभिरक्षतित्मना प्रजाः पुपोखपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावध्वर्जु आगतगुंरथेन सूर्यत्वचा मध्वा यज्ञगुं समञ्जाथे तं प्रत्नथायम्बेनश्चितरं देवानाम् तं प्रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हिखदगुंस्वरविदं प्रतीचीनं वृजनन्दो हसे धुनिमाशुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्पृश्निगर्भा ज्योतिर्जरायुरजसोऽभिमाने इममपागो सङ्गमे सूर्यस्य शिशुन्न विप्रामतिभिरिहन्ति चित्रं देवानामुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्स्यथानो विश्वं जगदभिपितवे मनीखा जदद्य कच्चवृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वशे तरऋण विश्वदरेशतो ज्योतिकृदसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्यार्कर्तोर्विततगुं सञ्जभार जदेदयुक्तहरितः सधस्थादाद्रात्रिवासस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरूपस्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः संभरन्ति बड्महा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमा पनश्यते धा देवमहा असि बटसूर्यस्रवसा महा असि सतरा देवमहा असि मह्ना देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसो निजाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः विप्रेता निरवद्यात तन्नो पित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिशन्ताभिचाकशीः
जामिखुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसीः पुरुखञ्जगत शिवेन वचसा त्वा गिरिशाच्चाबदामसि यथा नः सर्वमि जगदयक्ष्मगुं सोमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अह्युंश्च सर्वान् जम्भयन् सर्वाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुसरिताः सहस्रशो वैखागुहेड ईमहे असौजो वसर्पतिनीलग्रीवो बिलोहितः उतैनङ्गोपा अदृष्टन्नदृष्टन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथो जे अस्य सतवान्नो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्न्योर्ज्याम् जाश्च ते हस्त इखवः पराता भगवो बप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभूरस्य निखङ्गधिः जाते हे तिर्मि धुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज इकुधिस्तवारे अस्मन्निधे हितम् अवतत्य धनुष्ट्वगुं सहस्राक्षसते खुधे निषिज्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्भकं मान उक्षन्तमुत मान उक्षितं मानो बधीः पितरं मोत मातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तो केतनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखः मानो वीरानुद्रभामिनो बधिरेह विखमन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय त्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बबलुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौखधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोखाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभा यस्तेनानां पतये नमो नमो
निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघाघूंसद्भ्यो मुष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कोलोञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्योश्चद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपतिभ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भ्यकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनिभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीधुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्खीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शिभ्याय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च ज्ञाय च नमः सोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नम उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नम आशुखेणाय च शूरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते
च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो बीध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो बर्ख्याय च बर्ख्याय च नमो बात्याय च रेख्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमोऽग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्त्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किगुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम ईरिण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्ज्याय च नमो हृदयाय च निवेक्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुख्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च भिघ्नते च नम आखिदते च प्रखिदते च नम इखोकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वः किरीकेभ्यो देवानागो हृदयेभ्यो नमो बेचिन्वत्केभ्यो नमो विक्षीणत्केभ्यो नम आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेखां पशूनां माभेर्मा रोग्मोचनः किञ्चना ममत इमा रुद्रायतवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा शमशद्विपदे चतुःपदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनोः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिनो रुद्रस्य हेतिर्वृणक्तु परित्वे खस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्त्वनुक्ष्वमी ध्वष्टोकायतनयाय मृड मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं बिभ्रदागहि विकीर्द्रविलोहितनमस्ते अस्तु भगवः जास्ते सहस्रगो हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असंख्याता सहस्राणि जे रुद्रा अधिभूम्याम्
तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवगुंरुद्रा उपसृताः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि जे वृक्षे खूषकपिञ्जरा नीलग्रीवा विलोहिताः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि जे भूतानामधिपतयो विशिखाशः कपर्दिनः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि जे पथां पथि रक्षय ऐलवृदा आयुर्जुधः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि जेन्ने खुब्बिविध्यन्ति पात्रे खुपिबतो जनान्न तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि ज एतावन्तश्च भूया गुंसश्च दिशो रुद्राभितस्थिरे तेखा गुंसहस्रयोजनेव धन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजेखाम्बरेखमिखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिक्मो जश्च नो द्वेष्टितमेखाञ्जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखाम्बात इखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचिर्दशोदीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्च नो द्वेष्टितमेखाञ्जम्भे दध्मः हरिः ॐ मा वयगुंसोमव्रते तव मनस्तनूखो बिभ्रतः प्रजावन्तः सचेमहि एखते रुद्रभागः सहस्वस्राम्बिकया तञ्जुखस्वस्वा हैखते रुद्रभाग आखुस्ते पशुः अवरुद्रमदीमः जवदेवं त्र्यम्बकं जथा नो वस्य संस्करद्यथा नः श्रेयसंस्करद्यथा नो व्यवसाययात भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम्म सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मूजवतोतिः अवतत धन्वा पिनाकावसः कृत्तिवासा अहि गुंसन्नः शिवोतिः
त्र्यायुखञ्जमदग्नेः कश्यपस्य त्र्यायुखम् जद्देवे क्षुत्र्यायुखं तन्नो अस्तु त्र्यायुखम् शिवो नामासि स्वधितस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तयाम्यायुखेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय। हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासहुआंश्चाभियुग्वाच विक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जकना षड्भं तस्नाभ्यामीशानं मन्युना महादेवमन्तः परे शव्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः शिङ्गीनिकोश्याभ्याम् उग्रं लोहितेन मित्रगुं सौवर्त्येन रुद्रं दौर्वर्त्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य च कृच्छ्रवस्य वनिष्ठोः पशुपतेः पुरी तत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुसेभ्यः स्वाहा मागुसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मजभ्यः स्वाहा मजभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा बियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा। हरिः ॐ बाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जदनेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जदनेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परो गुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जदनेन कल्पन्ताम् ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बरेखिमा च मे द्राघिमा च मे वृद्धञ्च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे
महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिह्यमाडञ्च मे सूक्तञ्च मे सुकृतञ्च मे जदनेन कल्पन्ताम् ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नाम यच्च मे जीवातुश्च मे दीर्घायुतुवञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सुखाश्च मे सुदीनञ्च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसूश्च मे स्थिरञ्च मे लयश्च मे जदनेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणञ्च मे भद्रञ्च मे श्रेयश्च मे वसीयश्च मे जसश्च मे जदनेन कल्पन्ताम् ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृखिश्च मे वृष्टिश्च मे जैत्रञ्च म औद्भिद्यञ्च मे जदनेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुश्च मे प्रभुश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे क्षितञ्च मे नञ्च मे क्षुच्च मे जदनेन कल्पन्ताम् वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च मरिद्धञ्च मरिद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे जदनेन कल्पन्ताम् व्रीहयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे श्यामञ्च मे लोहञ्च मे सीसञ्च मे त्रपुच मे जदनेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्टपश्याश्च मे कृष्टपश्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षञ्च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् अग्गुंशुश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंसुश्च मे तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम्
आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जदनेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च म आधवनीयश्च मे वेदश्च मे बहिश्च मे ववृधश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मे रकश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दीतिश्च मे द्यौश्च मेऽङ्गुलयः शक्वरयो दिशश्च मे जदनेन कल्पन्ताम् व्रतञ्च ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्टिवे बृहद्रथन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च च मे नव च म एकादश च च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जदनेन कल्पन्ताम् चतस्रश्च मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्ताम् त्रयोविश्च मे द्वितीयवाट् च मे द्वितीयौहि च मे पञ्चाविश्च मे त्रिवत्सश्च त्रिवत्सा च मे तुर्जवाट् च तुर्जौहि च मे जदनेन कल्पन्ताम् पष्ठवाट् च पष्ठौहि च म उक्षा च वशा च रेखभश्च बेहच्च नड्वांश्च धेनुश्च जदनेन कल्पन्ताम् बाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहार्पतये स्वाहा नेमुग्धाय स्वाहा मुग्धाय वैनगुंशिनाय स्वाहा बिनगुंशिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराण्मित्राय जन्ता सिजमन ऊर्जित्वा वृष्ट्यैत्वा प्रजानान्त्वाधिपत्याय आयुर्जदनेन कल्पतां प्राणो जदनेन कल्पतां चक्षुर्जदनेन कल्पतां श्रोत्रन् जदनेन कल्पतां वाग्जदनेन कल्पतां मनो जदनेन कल्पतामात्मा जदनेन कल्पन्तां ब्रह्मा जदनेन कल्पतां ज्योतिर्जदनेन कल्पतां
स्वर्जदनेन कल्पतां पृष्ठं जदनेन कल्पतां जदन्यो जदनेन कल्पतां स्तोमश्च जजुश्च ऋक्षसाम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूमवेट् स्वाहा। हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामं प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातित्रिं बृहस्पतिं मे तद्दधातु शन्नो भवतु भुवनस्य जष्पतिः भूर्भुवः स्वः कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचष्टया वृता कस्त्वा सत्यो मदानामग्गो हिष्ठो मत्सदन्धसः दृढाचिदारुजेब्बशु अभिखुणः सखीनामविता चरित्रेणां शतं भवास्योतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृखन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्च तुक्पदे शन्नो मित्रः शंवरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुसन्नस्तपतु सूर्यः शन्नः क्रनिकद्देवः पर्जन्यो अभिवरेखतु आहानिशं भवन्तु नः षड्गुंरात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्रापूखणा वाजसातौषमिन्द्रा सोमासुविताय संजोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः श्योना पृथिविनो भवानक्षरा निवेशने जच्छानः शर्म सप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगुं हमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृगुं हमा ज्योक्ते सन्दृशिजीव्या संज्योक्ते सन्दृशिजीव्या सम्म नमस्ते हरसे शोचिखे नमस्ते अस्तुर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान् द्वेष्टिजं च वयं दुःखमः
तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। हरिः ॐ मा स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पय ओषधी खोपयो दिव्यन्तरिक्षे पयो धाः पयसवतीः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। ॐ शिवो नामासि स्वधीतिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्तयाम्यायुखे नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि परासुव जदभद्रन्तन्न आसुव द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे खाम्बा एकवेदाना गुरसो यत्साम सर्वे खामे वैनमे तद्वेदाना गुंरसेना विकिञ्चति। ॐ शान्ति शान्ति शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु।